विश्वस्योदयमानोऽपि तदनु प्राणं विहस्ते पुनः सूक्ष्याप्तीतरहानि साधनमलं मुक्तिश्रुतिर्विञ्जयन् स्वापं प्रापयति श्रमावहृदये कल्पावसाने च यः एवं इतरं गतिं गुरुतमं वन्दे रमावल्लभम् वसतु श्रीमदानन्दतीर्थेन्दुर्नो रसन्तरे यश्चन्द्रिका स्वान्तसन्तापं विनिकृन्तते पदवाक्यप्रमाणज्ञान प्रणम्य शिरसा गुरुं व्याकरिष्ये यथाबोधं विश्वस्य निरम् मिथ्या सिद्धान्त वैद्धान्त विध्वंसन विचक्षणः नयतीर्थाख्य धर्मं आसदानं वर्तन्ते पूर्वारित्थान्तरवये वैष्णवन्दे योगेन्द्रये श्री आढ्यन्तरवये मोक्षप्रयाते वीरेशनिकाल सेवा संप्राप्त विभवान् भगवान् परसुधा विकरावान् अदिम् सदा गमनेक विज्ञेयम् अनन्तिक्षराक्षरं नारायणं भवावन्दे निर्दोष अहेय सुखम् श्रीगुरुभ्यो नमः तत्र सदागमैक विज्ञेयम् इति प्रतिज्ञा आचार्यैः कृता पूर्वं तस्य एकशब्दस्य एके मुख्यार्थे केवले मुख्यान्ये केवले केवलाः तथा च केवले केवले एके मुख्यार्थे केवले तथा च प्रथम सदागमैः एकः नाम सदागमैः केवल अर्थे उच्यते प्रथमतया आचार्यैः नाम सदागमैः एव ज्ञायते भगवान् नारायणः दुरागमः तैः न ज्ञायते इति उक्तं सदागमैः तत्र इदानीं मुख्यत्वेन प्रतिपादितः अपि सः एव इति उच्यते सदागमैः मुख्यप्रतिपाद्य नाम सर्वे वेदाः यत्पदम् आमनन्ति इति उक्तं तथा च परममुख्यवृत्त्या विष्णुः एव सर्वत्र गीयते तदेव वेदे रामायणे चेत् पुराणे भारते तथा आदान्ते च मध्ये च विष्णुः सर्वत्र गीयते इति तस्य परन्तु तदर्थम् अत्र पूर्वपक्षः भवति वेदादिकं तु कर्मादि स्वरूपं बोधयति नाम कर्मपरः इति प्राभाकरणं मतं तदर्थे कार्यतावादः तथा च तत्र तस्मिन् प्रकरणे मम विषयः इयं माता अयं पिता स्वरूपोऽसि इत्यादि सिद्धमात्रज्ञापनेन पर्यवसितात् वाक्यस्य इति आचार्याणां मूलमस्ति तथा च पूर्वम् अत्रैव पूर्वम् आचार्यैः सिद्धान्तितं तथा च केवल सिद्धे अर्थे इति नियमः नास्तु कार्यस्य नियमः नास्तु परन्तु सिद्धान्ते एव व्युत्पत्ति गृहीते तथा च यत्र टीकास्पदैः तस्य विवरणं कृतं अस्माभिः निरूपितं नाम लघीयांश अयम् उपायः यः व्युत्पत्तिव्यवहारदर्शनः टीकास्पदे तथा च यः अस्माभिः प्रतिपादितं सः लघीयांश उपायः यद् भवद्भिः उक्तं वृद्धव्यवहारदर्शनेन बोधः भवति इति सः तु विस्मरणशीलः बालः सः वृद्धस्य गति अवगति अवलोक्य तथा च अनुमानं कृत्वा तेन ज्ञानं प्राप्नोति बोधः भवति इति तु बहु आयास अत्र अस्ति तदेव यत् अस्माभिः प्रतिपादितं स एव लघुयांश उपायः तथा च यद् इष्टसाधनं यः अयं माता अयं पिता इति तु बालस्य इष्टम् अतएव स एव पक्षः समीचीनः इति उक्तं तथा च अन्यः अपि दोषः अस्ति कल्पनागौरवदोषः उपास्ति इत्यपि प्रतिपादितं नाम एतत् कार्यस्य कार्यान्तरेण साकम् अन्वयः न भवति इति कारणेन सापि कल्पनागौरवदोषः भवति अस्माकं पक्षे तु योग्येतरान्विते स्वार्थे व्युत्पत्तिः लक्षणा इति अङ्गीकारात् षष्ठी इति अङ्गीकारात् तत्र तु दोषः नास्ति इति उक्तं तथा च तत्र कार्यस्य नाम गुणप्रधानभावेन निर्दोषः भवति ऋणप्रधानभावेन निर्दोषः भवति एकस्मिन् कार्ये कार्यस्य एकं तु कार्ये इति वक्तव्यं अथवा सिद्धान्ते कार्ये इति वक्तव्यं गवादिपदार्थं तु कार्यान्ते स्वार्थे इति वक्तव्यं तथा च प्रयोजनद्वैविध्य अङ्गीकारः अस्माकं पक्षे तु योग्येतरान्विते स्वार्थे इति पक्षे तु एकमेव प्रयोजनं भवति सः तत्र कल्पनागौरवदोषः अपि न भवति इति उक्तं परन्तु इदानीम् इतोपरि ते आक्षेपन्ति तथा च तथापि प्रामाण्यं न सिद्ध्यति किमर्थं चेत् कार्यबोधमन्तरेण नैराकाङ्क्षलक्षणस्य अभावः इति नाम नैराकाङ्क्षपदस्य अर्थः सम्पूर्णाकाङ्क्षा इति अस्ति यस्य प्रतिपादनानन्तरं
पुनराकांक्षा न भवति इति नैराकांक्षा नाम सम्पूर्ण आकांक्षा इत्यर्थः तथा च आकांक्षायाः शमनं भवेत् तदा वाक्यस्य पर्यवसानं भवति यत् वाक्यम् अपरिवर्तितं भवति तत्तु न्यूनता दोषयुक्तं भवति इति कारणेन यत् भवद्भिः प्रतिपादितं तत् अप्रामाणिकम् इति पूर्वपक्षः भवति तदर्थम् अत्र उदाहरणानि अपि टीकाकृत्पादैः दत्तानि टीकाकृत्पादैः तत्र नाम गौः अश्वः पुरुषः इति वा अथवा देवदत्तः पचति इति इत्यादिकं वा तदजातं तदपि अप्रामाणिकं न अप्रामाणिकं नाम इति आकांक्षायां न भवति इत्यर्थः प्रामाणिकं तत् कथमिति देवदत्तः पचति इति बोधः भवति खलु वस्तुतः तदर्थम् उक्तं तदा तत्र लट् अस्ति देवदत्तः पचति इति तेन परन्तु आकांक्षायाः शमनं न भवति पुनः देवदत्तः पचति नाम किं पचति अन्नं पचति वा किमपि नाम तत्र आकांक्षा भवत्येव अत एव तत्र तदपि नैराकांक्षां लक्षणं तत्र न आगतमिति कारणेन तदपि वाक्यं दोषयुक्तमेव भवति अप्रामाणिकमेव भवति परन्तु तत्र आगमनश्रेणिः अत्र एकः प्रश्नः नाम पूर्वपक्षस्य निरूपणं कृतं तद् अस्तु नाम पर्यवसानं न भवति मास्तु तेन अप्रामाण्यं कुतः तदर्थम् उच्यते तथा नास्ति तत्तु वाक्याभासत्वं तत्र आगतं कदाचित् न्यूनता दोषः भवति नाम अवश्यवक्तव्यस्य अकथनं न्यूनता अत एव तद् लक्षणं तत्र आगतमिति कारणेन अप्रामाण्यम् इति वाक्याभासः भवति तेन नैराकांक्षा न सिद्ध्यति तदेव अप्रामाणिकम् इति यदा पूर्वपक्षः भवति तदर्थम् आचार्यैः उच्यते इयं माता अयं पिता गुरुकोशी इत्यादि सिद्धमात्रज्ञापनेन पर्यवसितात् वाक्यस्य तस्य विवरणं करोति टीकाकृत्पादः एकः बालकः सः बाल्ये एव कश्चित् कारणात् मात्रापितृभ्यां वियुक्तः सः लोके अन्यान् मातृपितृवतां पश्यति सः स्वयम् अनुमिनोति ओ ममापि मातापिता स एव इति तथा च सः तदा जिज्ञासते कथं का मे माता को मे पिता कथं कुत्र वर्तते इत्यादिकं सः अधिकं जिज्ञासां कर्तुम् इच्छति तं प्रति कश्चित् वदति अयं ते पिता यः पाटलिपुत्रस्य राजा अस्ति भद्रसेनः इति तस्य महिषी अस्ति लीलावती सा तव माता इति इदानीं तथा च अस्य प्रश्नस्य अत्र कार्यस्वरूपप्रतिपादकम् एकमेव पदं नास्ति परन्तु यदा सः वदति तव पिता भद्रसेनः इति तस्य आकांक्षायाः शमनं भवति स केवल सिद्धमात्र पदेनैव बोधः जायते आकांक्षायाः शमनमपि भवति सः बालकः जानाति मम माता भद्रसेनस्य महिषी अस्ति लीलावती मम पिता तु भद्रसेनः सः पाटलिपुत्रस्य राजा अस्ति इति सः जानाति तस्य आकांक्षायाः शमनमपि भवति यदा सः अधिकं जिज्ञासा करोति कथं तौ पश्येयम् इति यः अधिकजिज्ञासां करोति तदर्थं तदा कश्चित् भवति अनेन पथा पाटलिपुत्रं प्रति याहि तथा च प्रथमवाक्ये एव तस्य आकांक्षायाः शमनं भवति यदा अधिकजिज्ञासां करोति तदा कार्य अनेन पथा याहि इति तदा कार्यबोधः भवति नाम कार्यकर्तुं तथा च एकः अयं दृष्टान्तः अन्यः दृष्टान्तः तु सुरूपोऽसि यः लोके स्वमुखम् अपश्यत् लोके केचन विरूपाः सन्ति केचन स्वरूपाः सन्ति सः स्वात्मनि सन्दिग्धे सः पश्यति कथमसि अहं स्वरूपोऽसि वा विरूपोऽसि वा इति तं प्रति कश्चित् आचष्टे स्वरूपोऽसि अत्रापि केवलं स्वरूपोऽसि इति कथनेनैव सः जानाति अहं स्वरूपोऽसि इति तथा च आकांक्षा विच्छेदः भवति अत एव वाक्यस्य पर्यवसानं भवत्येव यद् भवद्भिराक्षितं वाक्यपर्यवसितं न भवति इति तत्तु असमीचीनम् अत एव केवल सिद्धमात्र ज्ञापनेन बोध आकांक्षायाः शमनं भवति नैराकांक्षं लक्षणम् आगतम् इति सिद्धान्तः परन्तु एतत् सर्वं समीचीनं परन्तु अत्र प्रस्तुतविषयः तु वेदस्य विषये चर्चा क्रियते अत्र केवलं लौकिकदृष्टान्तकथनेन अयं माता अयं पिता इति दृष्टान्तकथनेन वेदे यत् उक्तं तस्य समन्वयः भवति वा इति पुनः आकांक्षा भवति तदर्थं टीकाकृत्पादैः उच्यते एतेन अनेन वेदयोजनामपि सूचयिता भवति आचार्यैः यत् उक्तं तेन वेदयोजनापि सूचिता भवति कथम् इति चेत् यः लोके कश्चित् सात्विक प्रकृतिवान् पुरुषः अस्ति सः सामान्यतः अस्य तन्वभुवनादेः कर्तारः
अस्ति इति सामान्यतः जानाति, तथा च सः अनुमिनोति यदा अस्य भुवनस्य कर्ता स्यात् तदा जगतः कर्ता अपि स्यादेव। तथा च अधिकजिज्ञासायां सत्यं सः वदति कथं तस्य साक्षात्कारः भवति अथवा सः कः इति यदा सः जिज्ञासते तदर्थं बन्धुरिव अयं वेदः तं प्रति परमात्मानं स्वरूपं बोधयति विज्ञानम् आनन्दं ब्रह्म इति। तथा च आदिपदेन सत्यं ज्ञानम् अनन्तं ब्रह्म, तथा च स निरवेष्ट निरवध्यः यः सर्वज्ञः स सर्ववित् इत्यादि वाक्यसङ्ग्रहः। तथा च तस्य स्वरूपं परमात्मा विज्ञानस्वरूपी अस्ति, आनन्दमय ओम आनन्दमय अभ्यासात् इति उक्तमस्ति। सः आनन्दस्वरूपी अस्ति, विज्ञानस्वरूपी अस्ति इति। तथा च आनन्दस्वरूपी अस्ति चेत् तस्य साक्षात्कारः कथं भवति इति सः पुनः जिज्ञासते। तदर्थम् उपासना विधीयते। उपासना आत्मावारे द्रष्टव्यः, श्रोतव्यो, मन्तव्यो, निधिध्यासितव्यः इत्यादि रूपा उपासना। आत्मावारे द्रष्टव्यश्चेत् श्रोतव्यः, मन्तव्यः इत्यादिकम्। परंतु उपासना यद्भवति तत्तु प्रक्षीण अंतःकरणमलस्यैव सम्भवति। नाम अंतःकरणशुद्धिद्वारा एव यत् उपासना क्रियते स एव तेनैव साक्षात्कारः भवितुम् अर्हति। तदर्थं कर्मादिकं विधीयते। तदर्थं कर्मादिकम् आहारः सन्ध्यामुपासीत अर्चतः प्राप्यत इत्यादिकं ज्योतिष्होमेन स्वर्गकामो विजेत इत्यादिकं तदर्थमेव कर्मादिकं प्रतिपादयति वेदः। तथा च कृष्णोऽपि वेदः परमात्मनः स्वरूप प्रतिपादनम् एव तस्य तात्पर्यम् इति सिद्ध्यति। अथवा अन्यापि पक्षः अस्ति, नाम अथवा वयं तु नाम संसारे भवामः, अत्र तु निष्कण्टकं सुखम् इति अस्ति। सुखस्य अनन्तरं दुःखं, दुःखस्य अनन्तरं सुखम् इतिवत् निष्कण्टकं सुखं कथं प्राप्नुयामः इति सर्वेषां जिज्ञासा भवति। तथा च सः एव सात्विकपुरुषः जिज्ञासां करोति कथम् इदं यत् मया दुःखादिकम् अनुभूयते तत् सर्वं स्वाभाविकं वा उत उपाधिभेदेन नाम देहान्तःकरणादि निमित्तेन मम दुःखादिकम् अनुभूयते वा इति सः जिज्ञासते। तदर्थं पुनः बन्धुरिव अयं वेदः वदति तत्त्वमसि, नाम तत् सदृशः त्वमसि इत्यर्थः। तद् ऐक्ये तात्पर्यं सिंहो देवदत्तः इत्यादि यत् सादृश्यम् उच्यते तथैव तत् सदृशः त्वमसि। नाम यथा परमात्मा निर्दुष्ट आनन्दस्वरूपी अस्ति तथा भवान् अपि स्वस्वयोग्यतानुसारेण निर्दुःख एव अस्ति, परन्तु यत् बन्धः अस्ति अनादि परमात्मनः एव, नाम अनादि अविद्या कर्म इत्यादि वशात् यः बन्धः अस्ति तेन भवान् दुःखादिकम् इदानीम् अनुभूयमानः अस्ति इति। तद् पुनः सः जिज्ञासते अर्थात् बन्धः अस्ति चेत् अस्य बन्धस्य निवृत्तिः कथं भवति इति सः पुनः जिज्ञासते। तदर्थं भवति यदा परमेश्वरः प्रसन्नः सन् तदा सः बन्धस्य निवृत्तिः भवति। नाम परमात्मनः अत्यर्थप्रसादस्य आवश्यकता अस्ति। तथा च परमात्मनः प्रसादः कथं भवति इति सः पुनः जिज्ञासते। परमात्मनः साक्षात्कारः कथं भवति, तथा च तदर्थम् उपासना विधीयते पुनः। तदर्थम् उपासना अपि तदेव यः प्रक्षीण अन्तःकरणमलस्यैव सम्भवति इति कारणेन तं प्रति पुनः वेदः कर्मादिकं बोधयति। अतः कृष्णोऽपि वेदः परमात्मनः स्वरूपे एव तस्य तात्पर्यमस्ति इति सिद्धं भवति। नाम कर्मणा ज्ञानमाप्नोति, ज्ञानेन तु अमृतिः भवति। कर्मणा अंतःकरणशुद्धिः भवति, अंतःकरणशुद्धिद्वारा उपासना क्रियते, परमात्मनः अत्यर्थप्रसादः भवति, प्रसादेन मोक्षः भवति इति सिद्धान्तः। तथा च सर्वमस्तु नाम इदं समीचीनं, परन्तु यत् उक्तं तस्य प्रमाणमस्ति वा। तथा च उच्यते आप्ततमः यः अस्ति भगवान् वेदव्यासः सूत्रकारः तेनैव निरूपितम् ओम् अन्यार्थं तु जैमिनिः प्रश्नव्याख्यानाभ्यां चैवमेके ओम् इति। नाम अत्र भगवन्श्रीकृष्णचैतन्येन अन्यपदस्य को अर्थः इति, तत्र अन्यपदस्य पूर्वद्वये सूत्रात् जगद्वाचित्वं पदं च जीवमुख्यप्राणलिङ्गाभ्याम् इति पदम् अनुवर्तनीयं, तस्य अनुकर्षः करणीयः। तथा च अन्यत् नाम अत्र जीवमुख्यप्राणाभ्याम् अन्यत् नाम परमात्मनः ज्ञानम् इति अर्थः भवति। तथा च तदर्थमेव आचार्याणां भाष्यमस्ति परमात्मज्ञानार्थमेव कर्मादिकं वदति इति जैमिनिः आचार्यः युक्तं मन्यते इति। नाम सर्वं यत् वेदे यत् कर्मादिकं प्रतिपादितं तत्तु परमार्थज्ञानार्थमेव तस्य पर्यवसानं भवेत् इति जैमिनिः आचार्यः मन्यन्ते। तस्य प्रश्नव्याख्यानाभ्याम् इति अस्ति। नाम प्रश्नः नाम अतः यत्र उक्तमस्ति कस्मिन् विज्ञाने सर्वमिदं विज्ञातं भवति इति प्रश्नः। तस्य उत्तरं तस्मै सः उवाच द्वे विद्ये वेदितव्ये परा च परा चैव इत्यादि रूपेण व्याख्यानं नाम उत्तरं।
तथा च अन्यः प्रश्नः अस्ति कथं नु भगवो स आदेशो भवति इति। तथा च तदर्थम् उत्तरं व्याख्यानम् उत्तरमस्ति यथा सौम्य एकेन मृत्पिण्डेन विज्ञातं सर्वमिदं विज्ञातं स्यात् इति उत्तरमस्ति। तथा एतादृशरीत्या जैमिनिः आचार्याः अपि तथैव वदन्ति कर्मादिकं यत् प्रतिपादनं वेदे यत् कर्मादिकं प्रतिपादनं तत्तु परमात्मज्ञानार्थमेव। तथा च आदिपदमस्ति तत्र तेन सूत्रत्रयग्रहः कर्तव्यः इति प्रायोगिकसमीक्षेन निरूपितं। नाम प्रतिज्ञा ओम प्रतिज्ञा सिद्धेर्लिङ्गम् आस्मरत्यः ओम तथा च ओम अभिव्यक्तेरिति काष्ठप्रश्नः ओम इत्यादिकं। तथा च प्रतिज्ञासिद्धेर्लिङ्गं नाम तत्र प्रतिज्ञा कृता नाम वेदे उक्तमस्ति नान्यः पन्थः अयनाय विद्यते। नाम ज्ञानेनैव परं पदं ज्ञानेनैव मोक्षः भवति चेत् तदर्थं कर्मादिकं फलमार्थं चेत् अङ्गतया करणत्वेन भवति। तथा च ओम उत्तरमिश्रितमेव भावादित् औडुलूमिः ओम इत्यस्ति। औडुलूमिः आचार्याः किं मन्यन्ते तेपि किं मन्यन्ते ते वदन्ति उत्तरमिश्रितः यः मुमुक्षुः अस्ति तेन कर्मादिकं साधनसाधकत्वेन भव्यम् इति तेषाम् अभिप्रायः। तथा च अवस्थिते इति काशीकृष्णः अस्ति। नाम तेषां काशीकृष्ण आचार्याणां मतं सर्वं ब्रह्मणि एव अवस्थितं। नाम ब्रह्मणि एव अवस्थितं नाम परमार्थज्ञानार्थमेव सर्वमस्ति कर्मादिकमपि तदर्थमेव। तेन कर्मादिकं कर्तव्यं तेन आत्मना अन्तःकरणशुद्धिद्वारा उपासना तेन परमात्मनः साक्षात्कारः भवितुमर्हति इति सूत्रत्रयेपि तदेव उक्तमस्ति। तत्र परस्पर व्यासशिष्याणां मध्ये विरोधः अपि नास्ति इति तत्त्वप्रकाशिकायां टीकाकृत्पादेन निरूपितं। केवलम् एकदेशस्य व्यासचित्ते आकाशम् अस्ति तस्य एकदेशः सर्वैः निरूपितं सर्वैः तत् प्रतिपादितम् इति तेषां विरोधाभिप्रायः अपि कृतः टीकाकृत्पादैः। तथा च किम् अन्ततो गत्वा वेदे यद् उक्तं कर्मादिकं तत्तु परमात्मज्ञानार्थमेव यद् कर्म नाम कार्य केवलं नाम ज्योतिषोमेन स्वर्गकामो येत इत्यादिकं यत् कर्म परं यद् व्याख्यातं तत् असमीचीनमेव। यस्तन्न वेद तन् वृथा करिष्यति इत्यपि उक्तं। तथा च यः तत् न वेद नाम परमात्मज्ञानार्थमेव कृष्णोपि वेदः वर्तते किं वृथा करिष्यति केवलं वेदपठनेन वा केवलं कर्मकाण्डेन वा किं भवति तस्य किमपि प्रयोजनं नास्ति इति उक्तं भवति। अनेन समग्रोऽपि वेदः परमात्मनः स्वरूपप्रतिपादने एव तस्य तात्पर्यमस्ति इति उक्तं भवति। एतेन अनुवादेन अस्मद्गुरुवन्तः भारतीयविद्यापीठं कुलदेवलक्ष्मीवेङ्कटेशार्येण श्रीधन्यकेशवपीठिकां श्रीकृष्णार्पणमस्तु। विषये वक्तव्यं किञ्चिदेव वदामि। तत्र उक्तमस्ति मध्वविजयस्य अनुवादः प्रचलति वेदान्तसन्ततकृतान्तरसं न विद्मः श्रेयो लभेमहि कथं नु वयं वदेति इति। तथा च ये मातृशानामपि श्रीमद् टीकाकृत्पादां श्रीमदाचार्याणां वाक्यस्य बोधः भवति वा न वा इति सन्देहे जाते वेदान्तसन्ततकृतान्तरसं कथं न विद्मः चेत् कथम् अस्माकं श्रेयस् भवति इति। तदर्थम् इदानीम् 8 वर्षाणि समागतानि इति मन्ये। तदर्थम् अयं प्रयत्नः यः कृतः तत्तु नाम किमपि न भूष्टान्ते नम उक्तिविधे इत्येव वक्तुं शक्यते। कृत्वा अस्माभिः हरये नमः। यं माता यं पिता इत्यादि पाठस्य अनुवादं कृतवते आनन्दाय आचार्ययोः अनुग्रहं सम्प्रार्थये। अयं तु वस्तुतः यथा तेन उक्तम् आगतवान् मम कृते भाष्यं पाठयतु उपनिषत् भाष्यं पाठयतु विद्यापीठं कृते आगतम्। अहम् उक्तवान् आदौ संस्कृतं पठतु तर्हि एव अहम् अग्रिमं पाठं पाठयामि। तदा सः उक्तवान् किम् आवश्यकं वा चिन्तयामि। सः उक्तवान् आगच्छतु एकवारम् इच्छति चेत् अग्रे गच्छामः अन्यथा मास्तु। ततः आगतवान् ततः रुचिः सञ्जाता। तदनन्तरं सर्वमपि अधीत्य संस्कृतस्य अध्ययनं कृत्वा मध्वविजयस्य अपि अध्ययनं कृतवान्। तदेव सङ्ग्रहरामायणस्य इदानीं तत्त्वनिर्णय तत्त्वसङ्ख्यानतत्त्वविवेकस्यापि मङ्गलं तत्र समाचरितम् अस्माभिः। इदानीं तत्त्वनिर्णयस्यापि प्रतिदिनम् अध्ययनं करोमि। भाषाज्ञानम् आसीत् वा? रामशब्दादेव पाठितम्। अन्यस्यापि ज्ञानं इदानीमपि कन्नडं पठितुं न शक्नोमि परन्तु तथैव बहु समीचीनतया अध्ययनं कृतवान्।
अनेन चिह्नेन संस्कृत सः मराठी मातृभाषा कन्नड एव सर्वं तत्रैव पठितवान् अनेन चिह्नेन संस्कृतभाषायाः अध्ययने उदासीनं भवति चेत् जीवनपर्यन्तम् अनुवादमेव पठित्वा वयं तथैव जीवनं यापयामः एकवर्षं तत्र संस्कृतम् अधीमहे तर्हि समग्र जीवनेपि तस्य स्वादं वयम् अनुभवितुं शक्नुमः इत्येव अस्य उद्देशः वर्तते तादृशायाम् आनन्दाय भगवतः वेदव्यासस्य अनुग्रहं प्रार्थये इदानीम् अग्रे